नास्ति जातु रिपुर्नाम मित्रं नाम न विद्यते। व्यवहाराच्च जायन्ते मित्राणि रिपवस्तथा। अयि व्यवहार कुशलाः नीतिपरायणाः वार्तावली प्रियाः संस्कृत समीक्षकाः। वार्तावल्याः 40+500तमे अंके तत्र भवतां समेषामपि हार्दं स्वागतं करोमि। नमः पुरस्सरम् अहमेषः गवीश द्विवेदी। स गवीशः अहमेष नारायण दत्तमिश्रः अपि अभिवादये सकलान् वार्तावली वीक्षकान् भाषा प्रेमिणः च। दर्शकाः, अस्मदीय प्रस्तुतिक्रमस्य आरम्भः भवति संस्कृत सुभाषितेन इति तु भवन्तः जानन्ति एव। तत्रापि प्रेरकं सुभाषितं प्रदर्शयितुं भवति अस्माकं यत्नः सर्वदा। तावत् प्रेरक सुभाषित प्रस्तुतिक्रमे अद्य समृद्धि संरक्षण भावख्यापकं सुभाषितम् इह प्रस्तुमः। आदौ यावच्चतस्रः प्रदिशश्चक्षुर्यावत् समश्नुते तावत् समयित्विन्द्रियं मयि तद्धस्ति वर्चसम्। चारों दिशाओं के विस्तार व नेत्रों की दृष्टि शक्ति की जागरूकता से युक्त ऐसी समृद्धि हमें प्राप्त हो, जहां प्रकृति के साथ पूर्ण संतुलन में रहकर पर्यावरण का संरक्षण हो और समस्त जीवन का सतत कल्याण सुनिश्चित हो। May we attain such prosperity that is endowed with the vast expanse of all four directions and the alert awareness of the eye's vision, where living in complete harmony with nature, the environment is preserved and the sustainable well-being of all life is ensured. समीचीनं सुभाषितं। समृद्ध्या सह संरक्षणं तु नितान्तम् अपेक्षितमेव। भवतु नाम तत् संरक्षणं संस्कृतेः जागतिक व्यवस्था परिभाषकाणां वार्तानां वा। एतदेव निध्याय विगत सप्ताहावधौ घटिताः समृद्धि संरक्षण ख्यापिकाः वार्ताः प्रस्तूयन्ते अत्र प्रवाहमय स्वरेण। फ्रांस स्लोवाकिया देशयोः यात्रायां प्रधानमन्त्री नरेन्द्र मोदी फ्रांस देशे असौ G7 इत्येतेन सम्बद्धे शिखर सम्मेलने सहभागितां कुर्यात्। वस्तुतः प्रधानमन्त्रिणः देशद्वयीयया 6 दिवसीय यात्रया विशेषतः रक्षा सहयोगेन सह कृत्रिम बुद्धिमत्ता स्वास्थ्यगत प्रविधि क्षेत्राणि इतोपि समृद्धानि भवेयुः इति सबलम् आशास्यते। प्रधानमन्त्री नरेन्द्र मोदी सर्वतः दीर्घकालं यावत् देशस्य नेतृत्वकर्ता प्रधानमन्त्री संवृत्तः। प्रधानमन्त्रिणा मोदिना देशस्य प्रथम प्रधानमन्त्रिणः पण्डित जवाहरलाल नेहरू इत्यस्य वर्षदशकानां पुरातनकीर्तिस्तम्भः ध्वस्तीकृतः। पश्चिमबङ्गालराज्ये अपि अन्ततः प्रवर्तिता अभवत् आयुष्मान भारत प्रधानमन्त्री जन आरोग्य योजना इति सार्वजनिक स्वास्थ्योपचारपरा विशिष्टा योजना। एतस्याः योजनायाः प्रवर्तकः 33 प्रदेशः अभवत् पश्चिमबङ्गालराज्यम्। केन्द्रीय गृहमन्त्री अमित शाहः आगामिनीं वार्षिकामरनाथ यात्राम् अभिलक्ष्य सुरक्षा संचालन सम्बद्धानां सज्जतानां समीक्षणार्थम् उच्चस्तरीय मन्त्रणायाः विहितवान् अध्यक्षताम्। अवधेयास्पदमस्ति यत् ऐषमः वार्षिकी अमरनाथ यात्रा जुलै मासस्य 3 दिनाङ्कतः समारप्स्यते। ऐषमः पदकन्दुक क्रीडा सम्बद्धा जगति सर्वथा प्रथिता फीफा विश्वचषक प्रतियोगिता जून मासस्य 11 दिनाङ्कात् समारब्धा। ध्यातव्यमस्ति यत् एतस्मिन् क्रमे संयुक्तराज्य अमेरिका, मेक्सिको, कनाडा इत्येतेन देशत्रयेण सम्मिल्य एतदायोजनमस्ति विधीयमानम् इति। दर्शकाः, संस्कृतभाषायाः संवर्धनार्थम् अनेक राज्येषु विविध कार्यक्रमाः आयोजिताः भवन्ति। तेषु एव अन्यतमे गुजरात राज्ये अनतिचिरमेव आयोजितः जातः कार्यक्रमविशेषः। एतदङ्के तदाधृतमेव वृत्तम् अवलोकयामः अत्र। सरल भाषा संस्कृतं न केवलं पठनीय विषयः एव, एतत्तु जीवन परिष्कर्तृ स्वरूपाधायकम् अपि। अतः एव एतस्य संवर्धनार्थं
प्रचारार्थं च विभिन्नाभिः संस्थाभिः यथावसरम् आयोजनानि अपि बहूनि विधीयन्ते। वस्तुतः एषा एव संस्कृतभाषा विद्यालयीयछात्राणां दैनन्दिनजीवनस्य विद्यालयीयवातावरणस्य अभिन्नाङ्गभूता जायेत इत्येतदर्थं गुजरातप्रशासनेन सद्यः एव विशिष्टः पदक्षेपः अस्ति विहितः। अहं संस्कृतशिक्षकः, मम कक्षायां तादृशं वातावरणं निर्मितमस्ति। संस्कृतसप्ताहमहोत्सवयोजनायाः अन्तर्गतं समारब्धायाः संस्कृतकक्षः इत्याख्यायाः योजनायाः कार्यान्वयनार्थं गुजरात राज्य संस्कृत बोर्ड इति परिषदा अनतिचिरमेव संस्कृतकक्षसंयोजकानाम् एकदिवसीयायाः राज्यस्तरीयकार्यशालायाः आयोजनं कृतम्। कार्यशालायाः आकर्षणकेन्द्रम् अवर्तत आदर्शसंस्कृतकक्षस्य प्रत्यक्षदर्शनम्। एतस्मिन् एव अवधौ संस्कृतसम्भाषणस्य अपि प्रदर्शनं तत्र अभवत्। विशेषज्ञानाम् अनुसारेण यदि संस्कृतकक्षेषु भाषाव्यवहारः नियमितरूपेण भविष्यति तर्हि विद्यार्थिषु भाषां प्रति सहजा रुचिः विकसिता भविष्यति। संस्कृतसंवादार्थम् उपयोक्ष्यमाणाः विभिन्नाः प्रकल्पाः अपि एतस्मिन् एव क्रमे चर्चितं गताः। कार्यशालायाः नवाचारपूर्णायाः शिक्षणसामग्र्याः विशेषप्रदर्शनं तत्र समभवत्। संस्कृतशिक्षणम् अधिकरोचकं, सरलं, प्रभावपूर्णं च कर्तुम् एतत् सर्वम् अपि आयोजनं सङ्कल्पितमासीत्। सहैव संस्कृतसाहित्यगताः सन्दर्भग्रन्थाः, संस्कृतभाषापराणि क्रीडनकानि अपि प्रत्यक्षतया प्रदर्शितानि। प्रविधिसत्रं तु दिल्लीस्थस्य संस्कृतसंवर्धनप्रतिष्ठानस्य पक्षतः तत्र संयोजितमासीत्। विशेषज्ञानां मार्गदर्शने समायोजितः शिक्षकाणां संस्कृतकक्षसंयोजकानां च उपस्थित्या पूर्णतां गतः संस्कृतकक्षपरः प्रकल्पविशेषः एषः न केवलं विद्यालयेषु अपि तु सामान्यजनेषु संस्कृताध्ययनं प्रति रुचिं नूनं वर्धयिष्यति। वस्तुतः अनेन प्रकल्पेन गुजरातराज्येन सह अधिदेशं संस्कृतविस्तरः तत्संवर्धनं च विशेषतः भविष्यति इत्यत्र नास्ति कथमपि संशयः। गवीशद्विवेदी विहितं वार्तावलीवृत्तं डीडी न्यूज़। आप फिक्र मत कीजिए खन्ना साहब, वादा तो कर दिया पर ये पहुंचेगा कैसे? एक दिन में मार्कशीट कैसे मिलेगी शालिनी को? कल संडे, मॉम की दवाइयाँ कल तक नहीं पहुंची तो पहुंच जाएगा। जो भी तुम चाहोगे वही पहुंचाऊंगा, एक दिन में डिलीवरी करके आऊंगा। सबको पता है कि मैं सबका दोस्त हूँ, हर सामान टाइम से पहुंचाने की ये बात है, दिल को दिल से मिलाने की ये बात है। ये है भारतीय डाक की नई 24 स्पीड पोस्ट सेवा। अब आपकी हर पोस्ट की गारंटीड डिलीवरी सिर्फ एक दिन में, ओटीपी की अतिरिक्त सुरक्षा के साथ। 24 स्पीड पोस्ट, भरोसा आपका, वादा हमारा। डाक सेवा, जन सेवा। दीदी, रोहिणी को क्या दूं बर्थडे गिफ्ट? ये रुपए डिजिटल गिफ्ट वाउचर दे दे। किधर मिलेगा? बैंक ऑफ बड़ौदा के बॉबी पे यूपीआई ऐप पर। मतलब बैंक ऑफ बड़ौदा में अकाउंट खोलना पड़ेगा ना? हाँ, लेकिन बॉबी पे के लिए कोई भी बैंक अकाउंट चलेगा। चैंपियंस कीप थिंग्स सिंपल, हाँ? बॉबी पे, वन यूपीआई ऐप फॉर एवरीवन। ए, तू चीटिंग मत कर। अरे आप आओ तो हर बार हारने पड़े तो चीटिंग गए। सर आप बहुत लकी है कि आपके बेटे ने हेल्थ इंश्योरेंस और बाकी सारी फॉर्मेलिटीज टाइम से पूरी कर दी है। मेरा बेटा? तो फिर आप? पॉलिसी बाजार। क्लेम के टाइम पे हमेशा आपकी हेल्प को तैयार। पॉलिसी बाजार, 1 करोड़ का हेल्थ इंश्योरेंस सिर्फ 550 रुपए महीने से शुरू। जब धरती चीर कर निकलता है लोहे का पत्थर और मिलता है मोंगिया के जोश से, फिर तपता है, पिघलता है और बनता है फौलाद। अब होता है सरिया सारी खूबियों के साथ। मोंगिया स्टील, मजबूत देश का मजबूत सरिया। कम समय में ज्यादा मुनाफा।
बस एक क्लिक में कमाल है। अनजान लिंक्स पर क्लिक मत कीजिए। RBI कहता है जानकार बनिए, सतर्क रहिए। गोल्डी छोले मसाले, जहाँ जाएं रिश्ते बनाएं। गोल्डी लाए हैं फ्रेश लॉक टेक्नोलॉजी, जो रखे मसालों को हर समय फ्रेश। गुजरात राज्य संस्कृत बोर्ड इत्यस्य संस्कृत कक्षपरः प्रकल्पः संस्कृति संस्कारादि संरक्षण क्रमे सततं साफल्यमाप्नुयात् इति अस्माकमपि शुभेच्छा। शास्त्र संरक्षणार्थमपि अनेके आचार्याः बद्धपरिकराः सन्ति। तेषु एव विशिष्टः कृतभूरि परिश्रमः वेदान्तशास्त्रमणिः प्रशासकः कुशलसङ्घटकः च आचार्यः अस्ति। एतस्मिन् अङ्के संवादातिथिः। आयान्तु श्रीमतः विचारान् तदीयानुभवान् च जानीमः। प्रियाः वार्तावली वीक्षकाः, नमो नमः। अद्य अस्मत्समक्षं वार्तावल्याः साक्षात्कारसरण्यां कश्चन विशिष्टः विद्वद्धूरिणः राजमानः अस्ति, येन अचिरमेव वस्तुतः भारतप्रशासनेन दीयमानः यः विशिष्टः सम्मानः अस्ति पद्मश्रीरूपः सः अर्जितः। तस्य नाम अस्ति, वस्तुतः असौ बहु श्रुतः, साम्प्रतं वस्तुतः येन विशिष्टा कीर्तिः अपि अधिगता। सः तथा विधः जनः अस्ति अद्य अस्मत्समक्षं प्रोफेसर् वेम्पटिकुटुम्बशास्त्रिवर्यः। नमो नमः। नमो नमः। सर्वादौ अहं ज्ञातुकामः यत् साम्प्रतमेव भवता पद्मश्री सम्माननं तावत् अर्जितमस्ति। कथमिव स्वके दायित्वे साम्प्रतं परिवर्तनं वीक्षते भवान्? मन्ये दायित्वविषये परिवर्तनविषयकः प्रश्नं भवान् एक एव अद्यपर्यन्तं कृतवान् अस्ति। सर्वे कथम् अनुभवति इत्येव पृच्छन्ति स्म। अनुभवस्तु समान एव सर्वेषां। सन्तोषेण सह एतादृशविशिष्टप्रशस्तीनां प्राप्त्या किञ्चित् दायित्वम् अधिकं भवति। सत्यं। सामाजिकं, सांस्कृतिकं, शिक्षाविषयकं। अतः अस्मदादीनां ये सर्वतः निवृत्तिमार्गे प्रवेष्टुम् उद्युक्ताः वर्तामहे, तेषां पुनः अत्यधिकप्रवृत्तिमार्गे अपि इतस्ततः गन्तव्यं भवति इति तेन किञ्चित् मनसि पुनरपि पुनः कथा पुनः आरब्धा इतिवत् एका भावना जाता। परन्तु तेन द्विगुणितोत्साहेन अस्मत् शक्त्यनुसारं पूर्वं साधितं यत् तदपेक्षया बहुगुणं किञ्चित् साधितुं मनः प्रवर्तते। ईश्वरेच्छा कथमस्ति न जाने। वस्तुतः संस्कृतसेवा भवता नाम बहु कृता अस्ति, कुलपतित्वमपि निर्व्यूढं। पुनरपि अहं प्रष्टुकामः यत् काः संस्कृतस्य द्वितीयाः विशेषताः याः भवन्तं सततं प्रेरितवत्यः अथ साम्प्रतमपि प्रेरयन्ति इति? गम्भीरप्रश्नं पृष्ट्वा निमेषद्वयं ददाति चेत् घण्टाद्वयेन समाधातव्यं भवति। अत्र संस्कृतं तु यावदधिकं वयं संस्कृते निमज्जनमात्मनः कुर्मः तावदधिकं गम्भीरम् अगाधं च तद्भवति। सत्यं। विशिष्य एकतः साहित्यम्, एकतः शास्त्राणि इति द्वयं वर्तते। साहित्येपि अस्माकं यत् साहित्यं वर्तते तद् उच्चकोटिकं वर्तते। यस्मात् एकस्मादपि श्लोकात् एकस्य पदस्य परिवर्तनं कर्तुं वयं न शक्ताः। एकं पदं परिवर्तयामश्चेत् स श्लोकः नष्ट एव भवति। तादृश उच्चकोटिक साहित्यसम्पत्तिः अस्मभ्यं दत्ता वर्तते। अतः तेन मनसः विलक्षणः, अनितरसाधारणः, अनन्यलभ्यः कश्चन अनुभवविशेषस्तु भवत्येव। शास्त्रेषु तु केवलम् एतदेव कथयामि, कम्प्यूटर् इत्यादि शास्त्रेषु यत् निशितपरीक्षणपूर्वकम् अत्यन्तसूक्ष्मातिसूक्ष्म विषयपरिग्रहणं कृत्वा कोडिङ्ग् इत्यादिकं करणीयं वर्तते इति अद्यत्वे तु सर्वे जानन्ति। अहं केवलं दर्शकमहोदयान् एतदेव निवेदयामि, अस्माकं शास्त्रीयसिद्धान्तानां परीक्षणे तादृशी एव पद्धतिः अवलम्बिता वर्तते। एकमपि सूक्ष्मांशम्
अस्माकं मूलग्रन्थकर्तारो वा व्याख्यातारो वा न परित्यक्तवन्तः। सर्वमेतद् अवगन्तव्यं चेत् केवलम् एकजन्म पर्याप्तं नास्ति। पर्याप्तं कुत्र, अंशतः अपि पर्याप्तं न भवति। सत्यं। वस्तुतः आधुनिकाः युवानः ये सन्ति, ये साम्प्रतं केवलं संस्कृतं प्रति मुग्धमानसाः एव, तान् उद्दिश्य भवान् किं सन्दिशेत् यत् वस्तुतः संस्कृतस्य प्रासङ्गिकता नाम विलक्षणतादि सन्दर्भं पुरस्कृत्य कथम् अस्ति, का अस्ति प्रासङ्गिकता वस्तुतः? अहं प्रासङ्गिकतां वदामि, शृणुयात् कः। अपि च प्रासङ्गिकता तु संस्कृतस्य सार्वकालिकी। यतोहि संस्कृते विद्यमानवेदसाहित्यमारभ्य लौकिकसाहित्यमपि भवतु, शास्त्राण्यपि भवन्तु, एकं कालखण्डं वा नो चेत् इदानीम् अपेक्षित प्रगतेः अनुकूलं वा चिन्तयित्वा किमपि न लिखितवन्तस्ते। ते शाश्वतधर्माणां विषये चिन्तनं कृतवन्तः। ये धर्माः 14 भुवनानां भूमेः मनुष्यसन्ततेः पर्यावरणस्य समग्रविश्वस्यापि धारकाः भवन्ति, तादृशधर्मविषये अस्माकं चिन्तनं प्रवृत्तम्। अतः संस्कृतस्य प्रासङ्गिकता इति प्रश्नः एव निरर्थकः। संस्कृतं तु सार्वकालिक प्रासङ्गिकं, न तु अद्य इति श्वः इति। परन्तु एतदेव अहं निवेदयामि, तात्कालिक प्रयोजनमुपलक्ष्य क्रियमाणसाधनया सह किञ्चित् सार्वकालिक प्रयोजनसिद्ध्यर्थमपि साधना करणीया वर्तते। अनया दृष्ट्या तादृशी साधना यदा करणीया भवति तर्हि संस्कृतमेव तदर्थं प्रभवति इति अहं विनिवेदयितुम् इच्छामि। वस्तुतः आधुनिकाः ये सन्ति ते भारतीयज्ञानपरम्परा मुखेन संस्कृतं प्रति नाम गन्तुकामाः, नाम इदानीं ते तथा दृश्यमानाः सन्ति। भारतीयज्ञानमुखेन ते संस्कृतं प्रति नाम गच्छन्तः सन्ति। तत्रापि परन्तु पृष्ठपेषणम् अधिकं जायमानमस्ति। एवं कथञ्चित् अनुभूतिः तत्र भवतः अस्ति वा? तत्र कः परिष्कारः? वस्तुतः इण्डियन् नालेड्ज् सिस्टम्स् सर्वे अपि संस्कृतमाध्यमेनैव सन्ति। अतः कञ्चित् कालं यावत् अनुवादग्रन्थाश्रयरूपेण यद्यपि ते IKS पर्स्यू कुर्वन्ति, तथापि कालान्तरे संस्कृतं प्रति तैः आगन्तव्यमेव भवति। अतः संस्कृतस्य किञ्चित् भविष्यम् उज्ज्वलं मया अनुभूयते। पृष्ठपेषणविषये किं भवति, अपरिहार्यं तद्भवति, किञ्चित् दूरम् अपरिहार्यं भवति। अस्माकं ग्रन्थेषु अपि पृष्ठपेषणव्यवहाराः सन्ति। यदि दुरूहः विषयः न दुरूह इत्येव न, प्राथमिकांशम् अनुक्त्वा उपरिष्टात् अंशं वक्तुं न शक्नोति, तर्हि प्राथमिकांशः द्वित्रिवारं यदा उक्तः पृष्ठपेषणं तु भवति। शास्त्रग्रन्थेष्वपि वयम् अनुभवामः, तथा नास्ति। परन्तु केवलं ये जनाः अत्र प्रवर्तन्ते, मम तेषु एषैव प्रार्थना वर्तते यत् झटिति निगमनादिकं न कुर्वन्तु, परीक्ष्य कुर्वन्तु। यद्वदन्ति IKS विषये तत् सम्यग्रूपेण परिशोध्य परीक्ष्य कुर्वन्तु। एक बॉडी भवेत्, अखिल भारतस्तरीय एक संस्था भवेत्, या संस्था एतत् IKS इन्पुट्स् इति ये वर्तन्ते तेषां प्रामाणिकता विषये परीक्ष्य प्रवर्तनार्थम् आदिशेत्। तेन किं भवति, किञ्चित् प्रामाणिकता वर्धिष्यते। नो चेत् यस्य हस्ते यत् पुस्तकम् उपलब्धं तत् पुस्तकमेव प्रमाणं नास्ति चेत् तदवलम्ब्य सः किञ्चित् वदति चेत् अप्रमाणमेव सर्वं भवति। परन्तु कार्यारम्भस्तरे एते दोषा इति न गणनीयाः। कार्यारम्भः सर्वोपि यस्मिन्नपि कस्मिन् क्षेत्रे एवमेव भवति। आरम्भस्तु जातः, गच्छता कालेन गङ्गापि प्रवाहशीलकारणात् निर्मला भवति। यदि प्रवाह एव न भवति गङ्गायाः तर्हि मालिन्यं स्यात्, तर्हि मलिना एव भवति। तर्हि एवमपि ज्ञानगङ्गा अपि प्रवृत्ता वर्तते। यदा प्रवृद्धा भवति, प्रवहति सम्यक्, कालेन सैव निर्मला भवति इत्याशया एव अस्माभिर्भाव्यम्। अस्तु, बहु सम्यक् महोदय। वस्तुतः अन्तिमः मम प्रश्नः साम्प्रतं यत्
आधुनिकाः युवानः अथवा नाम आधुनिकः समाजः संस्कृतं प्रति इतोपि अभिमुखः स्यात् तदर्थं नाम अनेके तत्र पदक्षेपाः विधीयमानाः सन्ति एव। तथापि भवतः यतोहि अनुभवः विशालः तर्हि स्वानुभवपुरस्सरं किमपि विशिष्टं तथ्यं ज्ञापयितुम् अर्हति भवान्? मम एकैव प्रार्थना वर्तते, कालानुसारं काश्चन विद्याः अधीतव्याः वर्तन्ते, तेऽपि न उपेक्ष्याः। यतोहि तासामेव कारणात् किञ्चित् समाजस्य राष्ट्रस्यापि उन्नतिर्जायमाना वर्तते। अतः तत्र न्यूना दृष्टिः न करणीया। परन्तु तेन सह यथावकाशं यथाशक्ति किञ्चित् रुचिं वर्धयित्वा संस्कृतमपि अध्येयं, येन आत्मा संस्कृतो भवति, आत्मनः सन्तोषो जायते। कालान्तरे संस्कृते विद्यमानविचाराणाम् अभिनव अद्यतनयुगे कथं प्रवर्तनमित्यत्र काश्चन आनुकूल्यताः भवितुमर्हन्ति। एवं बहु शोभनमाचार्याः, अत्र भवता विशिष्य वार्तावल्यै समयः प्रदत्तः, तदर्थम् अहं भवते तत्र वार्तावलीगणपक्षतः अथ समेषां दर्शकानां पक्षतः अत्र भवते पुनरपि धन्यवादान् विज्ञापयामि। नमो नमः। नमस्करो। मिलके कदम बढ़ाए, न्याय की राह अपनाए, ना खर्च ना देरी, लोक अदालत देगी राहत गहरी, एक ही दिन में मामला हल करवाए, कोर्ट की भाग दौड़ से बचाए। सुलभ समाधान, सहज प्रक्रिया, घर वापस सुख से जाएं। न्याय में न हो कोई बाधा, 1510 पर सहायता पाएं। लोक अदालत, त्वरित, निष्पक्ष और सुलभ न्याय। हर जीत की शुरुआत होती है छोटे छोटे कदमों से, और हर छोटी तैयारी बदल सकती है पूरा नतीजा। क्योंकि मैदान हो या जिंदगी, छोटी से छोटी तैयारी ही देती है प्रोटेक्शन, और प्रोटेक्शन ही देता है भरोसा। जैसे LIC की बीमा लक्ष्मी, एक खास प्लान सिर्फ महिलाओं के लिए, जहां छोटी बचत दे बड़ी सुरक्षा, ताकि जिंदगी के हर मैदान में आप रहे हर पल के लिए रेडी। LIC बीमा लक्ष्मी, रखे हर पल के लिए रेडी। थैंक यू। क्या बात है मिस NRI, बिग शॉट वेडिंग फोटोग्राफर बन गया है। क्या NRI? एक क्लाइंट मुझे UPI से पेमेंट करना चाहता है, लेकिन इंडिया में मेरे पास UPI नहीं है। बैंक ऑफ बड़ौदा का बॉबी पे UPI ऐप है ना, अपने NRO अकाउंट को बॉबी पे UPI ऐप के साथ लिंक कर, मैसेज सेंड या रिसीव कर। That's it? हाँ। Champions keep things simple, है ना? बॉबी पे, one UPI ऐप for everyone। बाबूजी के गुजर जाने के बाद ना बेटा एकदम अकेला पड़ गए थे। कभी कर्जा, कभी ब्याज। फिर एगो दिन लगा कि कोई अपना भी साथे खड़ा बा। मुसीबत के टाइम भी, बुआई और कटाई के टाइम भी, बीज से लेके बाजार तक, बस ई साथ ऐसे ही निभाते रहिए। 12 साल किसान कल्याण के, 12 साल विश्वास के, विकास के, जन कल्याण के। बीमारी हुई तो पता लगा कि हॉस्पिटल का बिल ऑफिस के हेल्थ इंश्योरेंस से कई गुना ज्यादा है। काश मैंने हेल्थ इंश्योरेंस लिया होता। पॉलिसी बाजार पे 1 करोड़ का हेल्थ इंश्योरेंस सिर्फ 550 रुपए महीने से शुरू। कैश है ना? भारत करता है डिजिटल भुगतान। हर लेन देन अब है आसान। गोल्डी छोले मसाले, जहाँ जाएं रिश्ते बनाएं। गोल्डी लाए हैं फ्रेश लॉक टेक्नोलॉजी, जो रखे मसालों को हर समय फ्रेश। दर्शकाः, अतः परं शास्त्रीयं गानम् अथ आधुनिक वाद्य विधानं युगपत् अनुभवितुं क्रमः अस्ति संस्कृत संगीत निर्झर्याः प्रस्तुतेः। काल गच्छति तदपि न
अपि न मुञ्चति आशावायुः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते प्राप्ते सन्निहिते मरणे नहि रक्षति दुःखे करणे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते सुमधुरा मनोहारिणी च प्रस्तुतिः एतादृशीनां वाद्यादिसमन्वितानां प्रस्तुतीनाम् अवलोकनेन श्रवणेन वा मनः भवति अत्यन्तम् आह्लादितम्। दर्शकाः अपि एतदर्थं प्रतिस्पन्दनानि अधिकानि लिखन्ति। भवत्सु ये नूतनाः दर्शकाः स्युः ते अपि एतद्विषये स्वप्रतिक्रियाः प्रदर्श्यमानेषु सङ्केतस्थलेषु अवश्यं लिखन्तु। भवल्लेखनेन प्रेरिताः वयं सोत्साहम् अग्रिमाङ्कस्य सज्जतार्थम् अग्रेसरन्तः अधुना विरामानुमतिं काङ्क्षामहे। आगामिनि अंके योगमये वातावरणे सयोगम् उपस्थास्यामः। भवन्तः अपि तदर्थं सज्जाः भवन्तु। अस्मभ्यं च अनुमतिं प्रयच्छन्तु। तावत् सर्वविधं शुभं कामयामहे। नमो नमः। गोविन्दं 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 गोविन्दं